पञ्चमदशकं दशकं 5 सुद्युम्न कथा। जातासुतेला मनुसप्तमस्य सम्प्रार्थितोऽनेन मुनिर्वसिष्ठः शम्भो कटाक्षेण सुतां कुमारं चक्रे सकालेन बभूव राजा। सुद्युम्न नामा मृगया विहारी गतो हयारूढ इलावृतं सः स्त्रीत्वं पुनः प्राप्य सुतं हिमांशोः वव्रे पतिं पुत्रमसूत चैषा। न्यवेदयत्सा गुरवे वसिष्ठाय येषा कदाचिन्निजपुंस्त्वकामम् तत्साधनार्थं हरमेव दध्यौ मुनिः प्रसन्नस्तमुवाच शम्भुः। इलावृतं मा पुरुषः प्रयाति चेत् सोऽस्त्वबला तदैव एवं मया निश्चितमेव सौम्य गौर्याः प्रसादाय भवान् प्रियो मे। न पक्षभेदोऽत्र ममास्ति गौरी भवांश्च तृप्तौ भवतां मदीयौ इतः परं तस्य मनोरपत्यं मासं पुमान् स्याद्वनिता च मासम्। एवं शिवोक्तेन मनोरपत्यं लब्ध्वा च पुंस्त्वं धरणीं शशास स्त्रीत्वे च हर्म्येषु निनाय कालं जनो न चैनं नृपमभ्यनन्दत्। पुरूरवस्यात्मसुतोऽर्पयित्वा राज्यं विरक्तो वनमेत्य भूपः श्रीनारदाद्लब्धनवार्णमन्त्रो भक्त्या सदध्यौ भवतारिणीं त्वाम्। सिंहाधिरूढामरुणाब्जनेत्रां त्वां सुप्रसन्नामभिवीक्ष्य नत्वा स्तुत्वा च भक्त्या स्थिरपुंस्त्वमेष लेभेत सायुज्यमवाप चान्ते। शौर्यं न वीर्यं न च पौरुषं मे नैवास्ति च स्त्रीसहजातितीक्षा मूढो न जानाम्यशुभं शुभं च देयं त्वया मे शुभमेव मातः। पश्यानि मातः प्रवरान् गुरुंस्ते कारुण्यतो मां सुपथा नयन्तु सत्सङ्गसम्भावितचित्तवृत्तिः भवानि ते देवी नमः प्रसीद। ॐ श्रीमात्रे नमः।